श्रीगुरुभ्यो नमः। हरिः ओम्। नवो नवो भवति जायमानोऽह्नाम् केतुरुषशामेत्यग्रे भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। कुञ्चुमाम्बा नीलमाम्बा समेत पोलमाम्बा देवी परिपूर्ण अनुग्रह सिद्धिरस्तु। भगवती सर्वात्मकः सुप्रीतः सप्रसन्नो वरदो भूत्वा सर्वेषां सह कुटुम्बानां च राजा धार्मिको विजयी भवतु। देशोऽयं निरपद्रवोऽस्तु। सर्वे जनाः सुखिनो भवन्तु। समस्त सन्मङ्गलानि सन्तु। सत्या एता आशिषः सन्तु। सकल कल्याण समृद्धिरस्तु। देवालये दर्शन प्राप्तिरस्तु। तथास्तु।